कृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्न सूर्याय नमः ॐ भीमन् देवा असपत्नघो सोवध्वम् महते क्षत्राय महते ज्येष्ठ्याय महते जानराज्यायेन्द्रस्येन्द्रियाय इमम मुख्यपुत्रममुख्यै पुत्रमस्यै वेश एकवो मे राजा सोमोऽस्माकम् ब्राह्मणानाघोराजा चन्द्राय नमः ॐ अग्निर्मूर्धा देवाः ककुत्पतेः पृथिव्याः अयम् अपाघुरेताघोषे जन्वते भौमाय नमः ॐ उद्बुद्ध्य स्वाग्ने प्रतिजागृहीत्वमिष्टा पूर्ते सद्गो सृजेथामयम् च अस्मिन् सधस्थे अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत बुधाय नमः ॐ बृहस्पते अधियदर्जो हरिहा यो मद्विभातिक्रतु मज्जनेघो जजेदयच्छ वसरित प्रजा ततदस्मासु द्रविणन्धे चित्रम् बृहस्पतये नमः ॐ मन्नाक् परिश्रुतो रसम् ब्रह्मणा व्यपिबच्छत्रम् पया सोमम् प्रजापतिः ऋतेन सत्यमिन्द्रियम् विपानघो शुक्रमन्धस इन्द्रस्येन्द्रियमिदम् पयोऽमृतम् मधु शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु प्रीतये शञ्जोरविस्रवन्तु नः शनेश्वराय नमः ॐ काण्डात् प्ररोहन्ति परुखः परुखस्परि देवानो दूर्वे प्रतनु सहस्रेण शतेन च राहवे नमः ॐ केतुम् कृणवन्न केतवे पेशो मर्जा अपेशसे समुखद्भिरजा यथाः केतवे नमः ॐ अग्नेर्जनित्रमसि वृषणोस्थ उर्वश्यस्यायोरसि पुरोरवा असि गायत्रेण त्वा छन्दसा मन्थामि त्रैष्टुभेन त्वा छन्दसा मन्थामि जागतेन त्वा छन्दसा मन्थामि मुग्धायै नमः।